भागो शान्तिः शान्तिरेव शान्तिः क्षमा शान्तिरेधि यदो यदः समेहसे ददो नो अभयं कुरु षण्णः गुरु प्रजाभयो भयान्नः पशुभ्यः सुसान्दर भवतु सर्वारिष्टसान्दर भवतु। श्रीमन्महागणाधिपते नमः। श्रीलक्ष्मीनारायणाभ्यां नमः। श्रीमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। सचीप्रन्त्राभ्यां नमः। श्रीमातृ पितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वाभ्यो देवीभ्यो नमः। एतत्कर्म प्रधान देवता भगवान श्री लक्ष्मी नारायणाभ्यां नमः। प्राणपुरुषोत्तमाय नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणे नमस्तुते। मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वज मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनोहरिः। ॐ विनायकं गुरुर्भानु ब्रह्मा विष्णु महेश्वरान् सरस्वती प्रणम्याद धर्म।